जय श्रीमन्नारायण। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। ओम नमो भगवते वासुदेवाय। अथ 3सप्ततितमोऽध्यायः। श्रीशुक उवाच। अयुते द्वेषतान्यष्टौ लीलया युधि निर्जिताः ते निर्गता गिरिद्रोण्यां मलिना मलवाससः क्षुत्क्षामाः शुष्कवदना संरोधपरिकर्षिताः ददृशुस्ते घनश्यामं पीतकौशेयवाससं श्रीवत्साङ्कं चतुर्बाहुं पद्मगर्भारुणेक्षणं चारुप्रसन्नवदनं स्फुरन्मकरकुण्डलं पद्महस्तं गदाशङ्खरथाङ्गैरुपलक्षितं किरीटहारकटककटिसूत्राङ्गदाचितं भ्राजदवरमणिग्रीवं निवीतं वनमालया पिबन्त इव चक्षुर्भ्यां लिहन्त इव जिह्वया जिघ्रन्त इव नासाभ्यां रम्भन्त इव बाहुभिः प्रणेमुर्हतपाप्मानो मूर्धभिः पादयोर्हरेः कृष्णसन्दर्शनाह्लादध्वस्तसंरोधनक्लमाः प्रशंसुर्ऋषिकेशं गिरिभिः प्राञ्जलयो नृपाः राजान ऊचुः। नमस्ते देवदेवेश प्रपन्नार्तिहराभ्यय प्रपन्नान् पायिनः कृष्ण निर्विण्णान् घोरसंसृतेः नैनं नाथान्वसूयामो मागधं मधुसूदन अनुग्रहो यद्भवतो राज्ञां राज्यच्युतिर्विभो राज्यैश्वर्यमदोन्नद्धो न श्रेयो विन्दते नृपः त्वन्मायामोहितो नित्या मन्यते सम्पदोचलाः मृगतृष्णां यथा बाला मन्यन्त उदकाशयम् एवं वैकारिकीं मायाम् अयुक्ता वस्तु चक्ष्यते। वयं पुरा श्रीमदनष्टदृष्टयो जिगीषयास्या इतरेतरस्पृधः घ्नन्तः प्रजास्वातिनिर्घृणाः प्रभो मृत्युं पुरस्त्वा विगणय्य दुर्मदाः त एव कृष्णाद्यगभीररंहसा दुरन्तवीर्येण विचालिताः श्रियः कालेन तन्वा भवतोऽनुकम्पया विनष्टदर्पाश्चरणौ स्मराम ते अथो न राज्यं मृगतृष्णिरूपितं देहेन शश्वत्पततारुजाम्भुवा उपासितव्यं स्पृहयामहे विभो क्रियाफलं प्रेत्य च कर्णरोचनम् तं नः समादिशोपायं येन ते चरणाब्जयोः स्मृतिर्यथा न विरमेत् अपि संसरतामिह कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। श्रीशुक उवाच। संस्तूयमानो भगवान् राजभिर्मुक्तबन्धनैः तानाह करुणस्तात शरण्यश्लक्ष्णया गिरा श्रीभगवानुवाच। अद्य प्रभृतिवो भूपा मय्यात्मन्यखिलेश्वरे सुदृढा जायते भक्तिर्बाढमाशंसितं तथा दिष्ट्याव्यवसितं भूपा भवन्त ऋतभासिणः श्रियैश्वर्यमदोन्नाहं पश्य उन्मादकं नृणां हैहयो नहुषो बेनो रावणो नरको परे श्रीमदाद् भ्रंसितास्थानाद् देवदैत्यनरेश्वराः भवन्त एतद्विज्ञाय देहाद्युत्पाद्यमन्तवत् मां यजन्तोध्वरैर्युक्ताः प्रजाधर्मेण रक्षथ सन्तन्वन्तः प्रजातन्तून् सुखं दुःखं भवाभवौ प्राप्तं च सेवन्तो मच्चित्ता विचरिष्यथ उदासीनाश्च देहादावात्मा रामाधृतव्रताः मय्यावेश्य मनः सम्यङ् मामन्ते ब्रह्म यास्यथ। श्रीशुक उवाच। इत्यादिश्य नृपान् कृष्णो भगवान् भुवनेश्वरः तेषां न्ययुङ्क्तपुरुषान् स्त्रियो मज्जनकर्मणि सपर्यां कारयामास सह देवेन भारत नरदेवोचितैर्वस्त्रैर्भूषणैस्रग्विलेपनैः भोजयित्वा वरान्नेन सुस्नातान् समलङ्कृतान् भोगैश्च विविधैर्युक्तान् ताम्बूलाद्यैर्नृपोचितैः
ते पूजिता मुकुन्देन राजानो मृष्टकुण्डलाः विरेजुर्मोचिताः क्लेशात् प्रावृडन्ते यथाग्रहाः रथान् सदस्वान् आरोप्य मणिकाञ्चनभूषितान् प्रीणय्य सुनृतैर्वाक्यैः स्वदेशान् प्रत्ययापयत् त एवं मोचिताः कृच्छ्राद् कृष्णेन सुमहात्मना ययुस्तमेव ध्यायन्तः कृतानि च जगत्पतेः जगदुः प्रकृतिभ्यस्ते महापुरुषचेष्टितं यथान्वशासद भगवान् तथा चक्रुरतन्द्रिताः जरासन्धं घातयित्वा भीमसेनेन केशवः पार्थाभ्यां संयुतः प्रायात् सह देवेन पूजितः गत्वा ते खाण्डवप्रस्थं शङ्खान् दध्मुर्जितारयः हर्षयन्तः स्वसुहृदो दुर्हृदां च सुखावहाः तच्छ्रुत्वा प्रीतमनस इन्द्रप्रस्थनिवासिनः मेनिरेमागधं शान्तं राजा चाप्तमनोरथः अभिवन्द्याथ राजानं भीमार्जुनजनार्दनाः सर्वमाश्रावयाञ्चक्रुरात्मना यदनुष्ठितं निशम्य धर्मराजस्तद्केशवेनानुकम्पितम् आनन्दाश्रुकलां मुञ्चन् प्रेम्णा नोवाच किञ्चन। हरिः ओम तत्सत्। श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे उत्तरार्धे कृष्णाद्यागमने 370तमोऽध्यायः। श्रीबालकृष्णचरणार्पणमस्तु। ओम नमो भगवते वासुदेवाय। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। श्रीकृष्ण गोविन्द हरे मुरारे हे नाथ नारायण वासुदेव। श्रीकृष्ण गोविन्द हरे मुरारे हे नाथ नारायण वासुदेव। अनंत वैकुंठ मुकुंद कृष्ण गोविंद दामोदर माधवेति। श्रीकृष्ण गोविंद हरे मुरारे हे नाथ नारायण वासुदेव। ओम नमो भगवते वासुदेवाय। अथ चतुस्सप्ततितमोऽध्यायः। श्रीशुक उवाच एवं युधिष्ठिरो राजा जरासन्धवधं विभोः कृष्णस्य चानुभावं तं श्रुत्वा प्रीतस्तमब्रवीत्। युधिष्ठिर उवाच एष्युस्त्रैलोक्यगुरवः सर्वे लोकमहेश्वराः वहन्ति दुर्लभं लब्ध्वा शिरसैवानुशासनम्। स भवान् अरविन्दाक्षो दीनानाम् ईशमानिनां दत्तेऽनुशासनं भूमन् तदत्यन्तविडम्बनं। न ह्येकस्याद्वितीयस्य ब्रह्मणः परमात्मनः कर्मभिर्वर्धते तेजो ह्रसते च यथा रवेः। न वै तेजितभक्तानां ममाहमिति माधव त्वं तवेति च नानाधिः पशूनामिव वैकृता। श्रीशुक उवाच इत्युक्त्वा यज्ञे काले बभ्रे युक्तान् सरित्विजः कृष्णानुमोदितः पार्थो ब्राह्मणान् ब्रह्मवादिनः। द्वैपायनो भरद्वाजः सुमन्तुर्गौतमोऽसितः वसिष्ठश्च वनः कण्वो मैत्रेयः कवशस्त्रितः। विश्वामित्रो वामदेवः सुमतिर्जैमिनिः क्रतुः पैलः पराशरो गर्गो वैशम्पायन एव च। अथर्वा कश्यपो धौम्यो रामो भार्गवासुरिः वीतिहोत्रो मधुच्छन्दा वीरसेनो कृतव्रणः। उपहूतास्तथा चान्ये द्रोणभीष्मकृपादयः धृतराष्ट्रः सहसुतो विदुरश्च महामतिः। ब्राह्मणाः क्षत्रिया वैश्याः शूद्रा यज्ञदिदृक्षवः तत्रेयुः सर्वराजानो राज्ञां प्रकृतयो नृप। ततस्ते देवयजनं ब्राह्मणाः स्वर्णलाङ्गलैः
कृष्ट्वा तत्र यथाम्नायं दीक्षयाञ्चक्रिरे नृपम् हैमाः किलोपकरणा वरुणस्य यथा पुरा इन्द्रादयो लोकपाला विरिञ्च भवसंयुताः सगणाः सिद्धगन्धर्वा विद्याधरमहोरगाः मुनयो यक्षरक्षांसि खगकिन्नरचारणाः राजानश्च समाहूता राजपत्न्यश्च सर्वशः राजसूयं समीयुस्म राज्ञः पाण्डुसुतस्य वै मेनिरे कृष्णभक्तस्य सूपपन्नमविस्मिताः अयाजयन् महाराजं याजका देववर्चसः राजसूयेन विधिवत् प्राचेतसमिवामराः सौत्ये हन्यवनीपालो याजकान् ससदस्पतीन् अपूजयन् महाभागान् यथावत् सुसमाहितः सदस्याग्र्यार्हणार्हं वै विमृशन्तः सभासदः नाद्य गच्छन् अनैकान्त्यात् स देवस्तदा ब्रवीत् अर्हति ह्यच्युतश्रैष्ठ्यं भगवान् सात्वतां पतिः एष वै देवताः सर्वा देशकालधनादयः यदात्मकमिदं विश्वं क्रतवश्च यदात्मकाः अग्निराहुतयो मन्त्राः साङ्ख्यं योगश्च यत्परः एक एवाद्वितीयो सा वै तदात्म्यमिदं जगत् आत्मनात्माश्रयः सभ्या सृजत्यवति हन्त्यजः विविधानीह कर्माणि जनयन् यदवेक्षया ईहते यदयं सर्वश्रेयो धर्मादिलक्षणम् तस्मात् कृष्णाय महते दीयतां परमार्हणम् एवं चेत् सर्वभूतानाम् आत्मनश्चार्हणं भवेत् सर्वभूतात्मभूताय कृष्णायानन्यदर्शिने देयं शान्ताय पूर्णाय दत्तस्यानन्त्यमिच्छता इत्युक्त्वा सह देवो भूत्तूष्णीं कृष्णानुभाववित् तच्छ्रुत्वा तुष्टुवुः सर्वे साधु साध्विति सत्तमाः श्रुत्वा द्विजेरितं राजा ज्ञात्वा हार्दं सभासदां समर्हयद् ऋषिकेशं प्रीतः प्रणयविह्वलः तत्पादाबवनिज्यापशिरसा लोकपावनीः सभार्यः सानुजामात्यः सकुटुम्बो वहन् मुदा वासोभिः पीतकौशेयैर्भूषणैश्च महाधनैः अर्हयित्वा श्रुपूर्णाक्षो नासकत् समवेक्षितुम् इत्थं सभाजितं वीक्ष्य सर्वे प्राञ्जलयो जनाः नमो जयेति नेमुस्तं निपेतुः पुष्पवृष्टयः इत्थं निशम्य दमघोषसुतः स्वपीठाद् उत्थाय कृष्णगुणवर्णनजातमन्युः उत्क्षिप्य बाहुमिदमाह सदस्यमर्षि संश्रावयन् भगवते परुषाण्यभीतः ईशो दुरत्ययः काल इति सत्यवती श्रुतिः वृद्धानामपि यद्बुद्धिर्बालवाक्यैर्विभिद्यते यूयं पात्रविदां श्रेष्ठा मामन्ध्वं बालभाषितं सदसस्पतयः सर्वे कृष्णो यत्सम्मतोर्हणे तपो विद्याव्रतधरान् ज्ञानविध्वस्तकल्मषान् परमर्षीन् ब्रह्मनिष्ठान् लोकपालैश्च पूजितान् सदस्पतीन् अतिक्रम्य गोपालः कुलपांसनः यथा काकः पुरोडासं सपर्यां कथमर्हति वर्णाश्रमकुलापेतः सर्वधर्मबहिष्कृतः स्वैरवर्ती गुणैर्हीनः सपर्यां कथमर्हति ययाति नैषां हि कुलं सप्तं सद्भिर्बहिष्कृतं वृथा पानरतं शश्वतसपर्यां कथमर्हति ब्रह्मर्षिसेवितान् देशान् हित्वैति ब्रह्मवर्चसं समुद्रं दुर्गमाश्रित्य बाधन्ते दस्यवः प्रजाः एवमादीन्य भद्राणि बभासे नष्टमङ्गलः नोवाच किञ्चित् भगवान् यथा सिंहशिवारुतम् भगवन्निन्दनं श्रुत्वा दुस्सहं तदसभासदः कर्णोऽपिधाय निर्जग्मुः सपन्तश्चेदीपं रुषा निन्दां भगवतः शृण्वन् तत्परस्य जनस्य वा ततो नापैति यः सोऽपि यात्यधः सुकृताच्युतः ततः पाण्डुसुताः क्रुद्धा मत्स्यकैकयसृञ्जयाः उदायुधाः समुत्तस्थुः शिशुपालजिगांसवः ततश्चैद्यस्त्वसम्भ्रान्तो जगृहे खड्गचर्मणि
भर्त्सयन् कृष्णपक्षीयान् राज्ञः सदसि भारत तावदुत्थाय भगवान् स्वान्निवार्य स्वयं रुषा शिरः क्षुरान्तचक्रेण जहारापततो रिपोः शब्दः कोलाहलोऽप्यासीत् शिशुपाले हते महान् तस्यानुयायिनो भूपा दुद्रुवुर्जीवितैषिणः चैद्यदेहोत्थितं ज्योतिर्वासुदेवमुपाविशत् पश्यतां सर्वभूतानाम् उल्केव भुवि खाच्युता जन्मत्रयानुगुणितवैरसंरब्धया धिया ध्यायंस्तन्मयतां यातो भावो हि भवकारणम् ऋत्विग्भ्यः ससदस्येभ्यो दक्षिणां विपुलामदात् सर्वान् सम्पूज्य विधिवच्चक्रे बभृतमेकराट् साधयित्वा क्रतुं राज्ञः कृष्णो योगेश्वरेश्वरः उवास कतिचिन्मासान् सुहृद्भिरभियाचितः ततोऽनुज्ञाप्य राजानम् अनिच्छन्तमपीश्वरः ययौ सभार्यस्सामात्यः स्वपुरं देवकीसुतः वर्णितं तदुपाख्यानं मया ते बहुविस्तरं वैकुण्ठवासिनोर्जन्म विप्रशापात् पुनः पुनः राजसूयाबभृत्येन स्नातो राजा युधिष्ठिरः ब्रह्मक्षत्रसभा मध्ये सुशुभे सुरराडिव राज्ञा सभाजिताः सर्वे सुरमानवखेचराः कृष्णं क्रतुं च संसन्तः स्वधामानि ययुर्मुदा दुर्योधनमृते पापं कलिं कुरुकुलामयं यो न सेहे श्रियं स्फीतां दृष्ट्वा पाण्डुसुतस्य तां य इदं कीर्तयेद् विष्णोः कर्म चैद्यवधादिकं राजमोक्षं वितानं च सर्वपापैः प्रमुच्यते। हरिः ओम तत्सत्। श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे उत्तरार्धे शिशुपालवधो नाम चतुस्सप्ततितमोऽध्यायः। श्रीबालकृष्णचरणार्पणमस्तु। ओं नमो भगवते वासुदेवाय। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। श्रीकृष्ण गोविन्द हरे मुरारे हे नाथ नारायण वासुदेव। श्रीकृष्ण गोविन्द हरे मुरारे हे नाथ नारायण वासुदेव। अनंत वैकुंठ मुकुंद कृष्ण गोविंद दामोदर माधवेति। श्रीकृष्ण गोविंद हरे मुरारे हे नाथ नारायण वासुदेव। ओं नमो भगवते वासुदेवाय। अथ पंचसप्ततितमोऽध्यायः। राजोवाच अजातशत्रोस्तं दृष्ट्वा राजसूयमहोदयं सर्वे मुमुदिरे ब्रह्मन् नृदेवा ये समागताः। दुर्योधनं वर्जयित्वा राजानः सर्षयःसुराः इति श्रुतं नो भगवन् तत्र कारणमुच्यताम्। ऋषिरुवाच पितामहस्य ते यज्ञे राजसूये महात्मनः बान्धवाः परिचर्यायां तस्यासन् प्रेमबन्धनाः। भीमो महानसाध्यक्षो धनाध्यक्षः सुयोधनः सहदेवस्तु पूजायां नकुलो द्रव्यसाधने गुरुशुश्रूषणे जिष्णुः कृष्णः पादावने जने परिवेषणे द्रुपदजा कर्णो दाने महामनाः युयुधानो विकर्णश्च हार्दिक्यो विदुरादयः बाल्लीकपुत्रा भूर्याद्या ये च सन्तर्दनादयः निरूपिता महायज्ञे नानाकर्मसु ते तदा प्रवर्तन्ते स्म राजेन्द्र राज्ञः प्रियचिकीर्षवः। ऋत्विक्सदस्य बहुवित्सु सुरित्तमेषु शिष्टेषु सुनृतसमर्हणदक्षिणाभिः चैद्ये च सात्वतपतेश्चरणं प्रविष्टे चक्रुस्ततस्त्वभृतस्नपनं द्युनद्याम्।
मृदङ्गशङ्खपणवधुन्धुर्यानकगोमुखाः वादित्राणि विचित्राणि नेदुराबभृतोत्सवे नर्तक्यो ननृतुर्रिष्टा गायका यूथसो जगुः वीणा वेणुतलोन्नादस्तेषां सद्दिवमस्पृशत् चित्रध्वजपताकाग्रैरिवेन्द्रस्यन्दनार्वभिः स्वलङ्कृतैर्भटैर्भूपा निर्ययुरुक्ममालिनः यदुसृञ्जयकाम्बोजकुरुकेकयकोसलाः कम्पयन्तो भुवं सैन्यैर्यजमानपुरःसराः सदस्यर्त्विकद्विजश्रेष्ठा ब्रह्मघोषेण भूयसा देवर्षिपितृगन्धर्वास्तुष्टुभुः पुष्पवर्षिणः स्वलङ्कृता नरा नार्यो गन्धस्रग्भूषणाम्बरैः विलिम्पन्त्यो विजर्हुर्विविधैरसैः तैलगोरसगन्धोदहरिद्रासान्द्रकुङ्कुमैः पुंभिर्लिप्ताः प्रलिम्पन्त्यो विजर्हुर्भारयोषितः गुप्तान्द्रिभिर्निरगमन्नुपलब्धुमेतद् देव्यो यथा दिवि विमानवरैर्नृदेव्यः तामातुलेयसखिभिः परिषिच्यमानाः सव्रीडहासविकसद्वदना विरेजुः ता देवरानुतसखीन् शिशिचुरधृतिभिः क्लिन्नाम्बरा बिवृतगात्रकुचोरुमध्याः औत्सुक्यमुक्तकवराच्यवमानमाल्याक्षोभं दधुर्मलधियां रुचिरैर्विहारैः ससम्राड्रथमारूढ सदस्वं रुक्ममालिनं व्यरोचत स्वपत्नीभिः क्रियाभिः क्रतुराडिव पत्नी संयाजाबभृत्यैश्चरित्वा ते तमृत्विजः आचान्तं स्नापयाञ्चक्रुर्गङ्गायां सह कृष्णया देवदुन्दुभयो नेदुर्नरदुन्दुभिः समं मुमुचुः पुष्पवर्षाणि देवर्षि पितृमानवाः सस्नुस्तत्र ततः सर्वे वर्णाश्रमयुता नराः महापातक्यपि यतः सद्यो मुच्येत किल्बिषात् अथ राजा हते क्षौमे परिधाय स्वलङ्कृतः ऋत्विक्सदस्य विप्रादीन् आनर्चाभरणाम्बरैः बन्धुज्ञातिनृपान् मित्रसुहृदोन्यांश्च सर्वशः अभीक्ष्णं पूजयामास नारायणपरो नृपः सर्वे जनाः सुरुचो मणिकुण्डलस्रग उष्णीशकञ्चुकदुकूलमहार्घ्यहाराः नार्यश्च कुण्डलयुगालकबृन्दजुष्टवक्त्रश्रियः कनकमेखलया विरेजुः अथर्त्विजो महाशीलाः सदस्या ब्रह्मवादिनः ब्रह्मक्षत्रियविट्शूद्रा राजानो ये समागताः देवर्षि पितृभूतानि लोकपालाः सहानुगाः पूजितास्तमनुज्ञाप्य स्वधामानि ययुर्नृपा हरिदासस्य राजर्षे राजसूयमहोदयं नैवातृप्यन् प्रशंसन्तः पिबन् मर्त्योऽमृतं यथा ततो युधिष्ठिरो राजा सुहृदसम्बन्धिबान्धवान् प्रेम्णा निवासयामास कृष्णं च त्यागकातरः भगवानपि तत्राङ्गन्यवात्सीत् तत्प्रियङ्करः प्रस्थाप्य यदुवीरांश्च साम्बादींश्च कुशस्थलीम् इत्थं राजा धर्मसुतो मनोरथमहार्णवं सुदुस्तरं समुत्तीर्य कृष्णेनासीद्गतज्वरः एकदान्तःपुरे तस्य वीक्ष्य दुर्योधनश्रियम् अतप्यद् राजसूयस्य महित्वं चाच्युतात्मनः यस्मिन्नरेन्द्रदितिजेन्द्रसुरेन्द्रलक्ष्मीर्नानाविभान्ति किल विश्वसृजोपक्लृप्ताः ताभिः पतीन्द्रुपदराजसुतोपतस्थे यस्यां विषक्तहृदयः कुरुराडतप्यत यस्मिंस्तदा मधुपतिर्महिषी सहस्रं श्रोणीभरेण शनकैकोणदङ्घ्रिशोभम् मध्ये सुचारुकुचकुङ्कुमसोडहारं श्रीमन्मुखं प्रचलकुण्डलकुन्तलाढ्यम् सभायां मयक्तृप्तायां क्वापि धर्मसुतोऽधिराट् भृतोऽनुजैर्बन्धुभिश्च कृष्णेनापि स्वचक्षुषा आसीनः काञ्चने साक्षात् आसने मघवानिव पारमेष्ठ्यश्रिया जुष्टस्तूयमानश्च बन्दिभिः तत्र दुर्योधनो मानी परीतो भ्रातृभिर्नृप किरीटमालिन्यविशद असि हस्तक्षिपन्नृषा
स्थलेभ्य गृह्णात् वस्त्रान्तं जलं मत्वा स्थले पतत् जले च स्थलवद् भ्रान्त्या मयमाया विमोहितः जहास भीमस्तं दृष्ट्वा स्त्रियो नृपतयो परे निवार्यमाणा अप्यङ्गराज्ञा कृष्णानुमोदिताः सव्रीडितो वाग्वदनो रुषाज्वलन् निष्क्रम्य तूष्णीं प्रययौ गजाह्वयम् हा हेति शब्दः सुमहानभूत्सताम् अजातशत्रुर्विमना इवाभवत् बभूव तूष्णीं भगवान् भुवो भरं समुज्जिहीर्षुर्भ्रमति स्म यदृशा एतत्ते भीतं राजन् यत्पृष्टोऽहमिह त्वया सुयोधनस्य दौरात्म्यं राजसूये महाक्रतौ हरिः ओम तत्सत्। श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे उत्तरार्धे दुर्योधनमानभङ्गो नाम पञ्चसप्ततितमोऽध्यायः। श्रीबालकृष्णचरणार्पणमस्तु। ॐ नमो भगवते वासुदेवाय कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। श्रीकृष्ण गोविन्द हरे मुरारे हे नाथ नारायण वासुदेव। श्रीकृष्ण गोविन्द हरे मुरारे हे नाथ नारायण वासुदेव। अनंत वैकुंठ मुकुंद कृष्ण गोविंद दामोदर माधवेति। श्रीकृष्ण गोविंद हरे मुरारे हे नाथ नारायण वासुदेव। ॐ नमो भगवते वासुदेवाय। अथ षट्सप्ततितमोऽध्यायः। श्रीशुक उवाच अथान्यदपि कृष्णस्य शृणु कर्माद्भुतं नृप। क्रीडा नरशरीरस्य यथा सौभपतिर्हतः शिशुपालसखः साल्वो रुक्मिण्युद्वाह आगतः यदुभिर्निर्जितः सङ्ख्ये जरासन्धादयस्तथा साल्वः प्रतिज्ञामकरोत् शृण्वतां सर्वभूभुजाम् अयादवीं क्ष्मां करिष्ये पौरुषं मम पश्यत इति मूढप्रतिज्ञाय देवं पशुपतिं प्रभुम् आराधयामास नृप पांसु मुष्टिं सकृद्ग्रसन्। संवत्सरान्ते भगवान् आशुतोष उमापतिः वरेण छन्दयामास साल्वं शरणमागतम्। देवासुरमनुष्याणां गन्धर्वोरगरक्षसाम् अवेद्यं कामगं बभ्रे शयानं वृष्णिभीषणं तथेति गिरिशादिष्टो मयः परपुरञ्जयः पुरं निर्माय साल्वाय प्रादात् सौभमयस्मयं सलब्ध्वा कामगं यानं तमोधाम दुरासदं ययौ द्वारवतीं साल्वो वैरं वृष्णिकृतं स्मरन् निरुध्य सेनया साल्वो महत्या भरतर्षभ पुरीं बभञ्जो पवनान्युद्यानानि च सर्वशः सगोपुराणि द्वाराणि प्रासादाट्टालतोलिकाः विहारान् सविमानाग्र्यान् निपेतुः शस्त्रवृष्टयः शिलाद्रुमाश्चासनयः सर्पा आसारशर्कराः प्रचण्डश्चक्रवातो भूद्रजसाच्छादिता दिशः इत्यर्द्यमाना सौभेन कृष्णस्य नगरी वृषम् नाभ्यपद्यत सम्राजन् त्रिपुरेण यथा मही प्रद्युम्नो भगवान् वीक्ष्य बाध्यमाना निजाः प्रजाः मा वैष्टेत्यभ्यधात् वीरो रथारूढो महायशाः सात्यकिश्चारुदेषणश्च साम्बो क्रूरः सहानुजः हार्दिक्यो भानुबिन्दश्च गदश्च सुखसारणौ अपरे च महेश्वासा रथयूथपयूथपाः निर्ययुर्दंसिता गुप्ता रथे भास्वपदातिभिः ततः प्रववृते युद्धं साल्वानां यदुभिः सह यथा सुराणां विबुधैस्तुमुलं लोमहर्षणं ताश्च सौभपतेर्माया दिव्यास्त्रैरुक्मिणीसुतः क्षणेन नाशयामास नैशं तमैवोष्णगुः
बिव्याध पञ्चविंशत्या स्वर्णपुङ्खैरयो मुखैः साल्वस्य ध्वजिनीपालं सरैः सन्नतपर्वभिः सतेनाताडयत्साल्वम् एकैकेनास्य सैनिकान् दशभिर्नेत्रीन् वाहनानि त्रिभिस्त्रिभिः तदद्भुतं महत्कर्म प्रद्युम्नस्य महात्मनः दृष्ट्वा तं पूजयामासु सर्वे स्वपरसैनिकाः बहुरूपैकरूपं तददृश्यते न च दृश्यते मायामयं मयकृतं दुर्विभाव्यं परैरभूत् क्वचिद् भूमौ क्वचिद् व्योम्नि गिरिर्मूर्ध्नि जले क्वचिद् अलातचक्रवद् भ्राम्यत् सौभं तद् दुरवस्थितं यत्र यत्रोपलक्ष्येत स सौभः सह सैनिकः साल्वस्ततस्ततो मुञ्चन् शरान् सात्वतयूथपाः शरैरग्न्यर्कसंस्पर्शैरासि विषदुरासदैः पीड्यमानपुरानीकः साल्वो मुह्यत् परेरितैः साल्वानीकपशस्त्रौघैर्वृष्णिवीराभृशार्दिताः न तत्यजूरणं स्वं स्वं लोकद्वयजिगीषवः साल्वामात्योद्यमान्नाम प्रद्युम्नं प्राक्प्रपीडितः आसाद्य गदया मौर्व्या व्याहत्य व्यनदद्बली प्रद्युम्नं गदया शीर्णवक्षस्थलमरिन्दमम् अपोबाहरणात् सूतो धर्मविद् दारुकात्मजः लब्धसंज्ञो मुहूर्तेन कार्ष्णिः सारथिमब्रवीत् अहो असाद्विदं सूत यद्रणान्मेपसर्पणं न यदूनां कुले जातः श्रूयते रणविच्युतः विना मत्क्लीबचित्तेन सूतेन प्राप्तकिल्बिषात् किं नु वक्षेऽभिसङ्गम्य पितरौ रामकेशवौ युद्धात् सम्यक् अपक्रान्तः पृष्टस्तत्रात्मनः क्षमम् व्यक्तं मे कथयिष्यन्ति हसन्त्यो भ्रातृजामयः क्लैब्यं कथं कथं वीर तवान्यैः कथ्यतां मृधे सारथिरुवाच धर्मं विजानतायुष्मन् कृतमेतन्मया विभो सूतः कृच्छ्रगतं रक्षेत् रथिनं सारथिं रथि एतद् विदित्वा तु भवान् मया पूबाहितो रणात् उपसृष्टः परेणेति मूर्छितो गदया हतः हरिः ओम तत्सत्। श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे उत्तरार्धे साल्वयुद्धे षट्सप्ततितमोऽध्यायः। श्रीबालकृष्णचरणार्पणमस्तु। ओं नमो भगवते वासुदेवाय कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। श्रीकृष्ण गोविन्द हरे मुरारे हे नाथ नारायण वासुदेव। श्रीकृष्ण गोविन्द हरे मुरारे हे नाथ नारायण वासुदेव। अनंत वैकुंठ मुकुंद कृष्ण गोविंद दामोदर माधवेति। श्री कृष्ण गोविंद हरे मुरारे हे नाथ नारायण वासुदेव। ओं नमो भगवते वासुदेवाय। अथ सप्तसप्ततितमोऽध्यायः। श्रीशुक उवाच सतूपस्पृश्य सलिलं दंसितो धृतकार्मुकः नयमां द्युमतः पार्श्वं वीरस्येत्याह सारथिं विधमन्तं स्वसैन्यानि द्युमन्तं रुक्मिणीसुतः प्रतिहत्य प्रत्यविद्यन्नाराचैरष्टभिस्मयन् चतुर्भिश्चतुरो बाहान् सूतमेकेन चाहनत् द्वाभ्यां धनुश्च केतुं च शरेणान्येन वै शिरः गदसात्यकिसाम्बाद्या जघ्नो सौवपतेर्बलं पेतुः समुद्रे सौभेयाः सर्वे सञ्छिन्नकन्धराः एवं यदूनां साल्वानां निघ्नतामितरेतरं युद्धं तृणवरात्रं तद् अभूत्तुमुलमुल्बणम् इन्द्रप्रस्थं गतः कृष्ण आहूतो धर्मसूनुना राजसूयेथ निर्वृत्ते शिशुपाले च संस्थिते
कुरु वृद्धाननुज्ञाप्य मुनींश्च ससुतां पृथां निमित्तान्यतिघोराणि पश्यन् द्वारवतीं ययौ आह चाहमिहायात आर्यमिश्राभिसङ्गतः राजन्याश्चैद्यपक्षीया नूनं हन्युः पुरीं मम वीक्ष्य तत्कदनं स्वानां निरूप्य पुररक्षणं सौभं च साल्वराजं च दारुकं प्राह केशवः रथं प्रापय मे सूत साल्वस्यान्तिकमासु वै सम्भ्रमस्तेन कर्तव्यो मायावी सौभराडयम् इत्युक्तश्चोदयामास रथमास्थाय दारुकः विसन्तं ददृशुः सर्वे स्वे परे चारुणानुजं साल्वश्च कृष्णमालोक्य हतप्रायबलेश्वरः प्राहरत् कृष्णसूताय शक्तिं भीमरवां मृधे तामापतन्तीं नवसि महोल्कामिव रंहसा भासयन्तीं दिशः सौरिः सायकैः सतधाच्छिनत् तं च षोडशभिर्विद्ध्वा बाणैः सौभं चखे भ्रमत् अविद्यच्छरसन्दोहैः खं सूर्य इव रश्मिभिः साल्वसौरेस्तुतोः ससार्ङ्गं सार्ङ्गधन्वनः बिभेदन्यपतद्हस्ताद् सार्ङ्गमासीत्तदद्भुतं हाहाकारो महानासीत् भूतानां तत्र पश्यतां विनद्य सौभराडुच्चैरिदमाह जनार्दनं यत्त्वया मूढनः सख्युर्भ्रातुर्भार्या हृते क्षतां प्रमत्तः सभामध्ये त्वया व्यापातितः सखा तं त्वाद्य निशितैर्बाणैरपराजितमानिनं नयाम्य पुनरावृत्तिं यदि तिष्ठेर्ममाग्रतः। श्रीभगवानुवाच वृथा त्वं कथसे मन्द न पश्यस्यन्तिकेन्तकं पौरुषं दर्शयन्ति स्म शूरा न बहुभाषिणः इत्युक्त्वा भगवान् साल्वं गदया भीमवेगया तताडजत्रौ संरब्धः स च कम्पे बमन्नसृक् गदायां सन्निवृत्तायां साल्वस्त्वन्तरधीयत ततो मुहूर्तागत्य पुरुषः शिरसाच्युतं देवक्या प्रहितोऽस्मीति नत्वा प्राह वचो रुदन् कृष्ण कृष्ण महाबाहो पिता ते पितृवत्सल बद्ध्वा पनीतः साल्वेन सौनिकेन यथा पशुः निशम्य विप्रियं कृष्णो मानुषीं प्रकृतिं गतः विमनस्को घृणी स्नेहाद् बभासे प्राकृतो यथा कथं राममसम्भ्रान्तं जित्वा जेयं सुरासुरैः साल्वेनाल्पीयसा नीतः पिता मे बलवान् विधिः इति ब्रुवाणे गोविन्दे सौभराट् प्रत्युपस्थितः वसुदेवमिवानीय कृष्णं चेदमुवाच सः एष ते जनिता तातो यदर्थमिह जीवसि वदिष्ये वीक्षतस्ते मूम् ईशश्चित् पाहि बालिश एवं निर्भर्त्स्य मायावी खड्गेनानकदुन्दुभेः उत्कृत्य शिरादाय खस्थं सौभं समाविशत् ततो मुहूर्तं प्रकृतावुपप्लुतः स्वबोध आस्ते स्वजनानुसङ्गतः महानुभावस्तदबुध्यदासुरीं मायां ससाल्वप्रसृतां मयोदितां न तत्र दूतं न पितुः कलेवरं प्रबुद्ध आजौ समपश्यदच्युतः स्वाप्नं यथा चाम्बरचारिणं रिपुं सौवस्थमालोक्य निहन्तुमुद्यतः एवं वदन्ति राजर्षे ऋषयः केचनान्विताः यत्स्ववाचो विरुध्येत नूनं तेन स्मरन्त्युतः क्व शोकमोहौ स्नेहो वा भयं वा यज्ञसम्भवाः क्व चाखण्डितविज्ञानज्ञानैश्वर्यस्त्वखण्डितः यत्पादसेवोर्जितयात्मविद्यया हिन्वन्त्यनाद्यात्मविपर्ययग्रहं लभन्तात्मीयमनन्तमैश्वरं कुतो नु मोहः परमस्य सद्गतेः तं शस्त्रपूगैः प्रहरन्तमोजसा साल्वं शरैः सौरिरमोघविक्रमः विद्ध्वाच्छिनद्बर्मधनुःशिरोमणिं सौभं च शत्रुर्गदयारुरोजः तत्कृष्णहस्ते ऋतया विचूर्णितं पपात तोये गदया सहस्रधा विसृज्य तद्भूतलमास्थितो गदाम् उद्यम्य साल्वोच्युतमभ्यगाद्रुतम् आधावतः सगदं तस्य बाहुं भल्लेन छित्त्वा थरथाङ्गमद्भुतं बधाय साल्वस्य लयार्कसन्निभं बिभ्रद बभौ सार्क इवोदयाचलः
जहार तेनैव शिरः सकुण्डलं किरीटयुक्तं पुरुमायिनो हरिः वज्रेण वृत्रस्य यथा पुरन्दरो बभूव हाहेति वचस्तदा नृणां तस्मिन् निपतिते पापे सौभे च गदया हते नेदुर्दुन्दुभयो राजन् दिवि देवगणेरिताः सखीनाम् अपचितिं कुर्वन् दन्तवक्त्रोरुषाभ्यगात्। हरिः ओम तत्सत्। श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे उत्तरार्धे सौभवधो नाम सप्तसप्ततितमोऽध्यायः। श्रीबालकृष्णचरणार्पणमस्तु। ओं नमो भगवते वासुदेवाय। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। श्रीकृष्ण गोविन्द हरे मुरारे हे नाथ नारायण वासुदेव। श्रीकृष्ण गोविन्द हरे मुरारे हे नाथ नारायण वासुदेव। अनंत वैकुंठ मुकुंद कृष्ण गोविंद दामोदर माधवेति। श्रीकृष्ण गोविंद हरे मुरारे हे नाथ नारायण वासुदेव। ओं नमो भगवते वासुदेवाय। अथ अष्टसप्ततितमोऽध्यायः। श्रीशुक उवाच शिशुपालस्य साल्वस्य पौण्ड्रकस्यापि दुर्मतिः परलोकगतानां च कुर्वन् पारोक्ष्यसौहृदम्। एकः पदातिसङ्क्रुद्धो गदापाणिः प्रकम्पयन् पद्भ्यामिमां महाराज महासत्त्वो व्यदृश्यत। तं तथा यान्तमालोक्य गदामादाय सत्वरः अवप्लुत्य रथात् कृष्ण सिन्धुं बेलेव प्रत्यधात्। गदामुद्यम्य कारुषो मुकुन्दं प्राह दुर्मदः दिष्ट्या दिष्ट्या भवान् अद्य मम दृष्टिपथं गतः। त्वं मातुलेयो नः कृष्ण मित्रधुङ्मां जिघांससि अतस्त्वां गदया मन्द हनिष्ये वज्रकल्पया। तर्ह्यानृण्यमुपैम्यज्ञ मित्राणां मित्रवत्सलः बन्धुरूपमरिं हत्वा व्याधिं देहचरं यथा। एवं वृक्षैस्तुदनवाक्यैः कृष्णं तोत्रैरिव द्विपं गदया ताडयन् मूर्ध्नि सिंहवद्व्यनदच्च सः। गदयाभिहतोऽप्याजौ न च चालयदुद्वहः कृष्णोऽपि तमहन् गुर्व्या कौमोदक्यास्तनान्तरे। गदा निर्भिन्नहृदय उद्ममन् रुधिरं मुखात् प्रसार्य केशवाह्वङ्घ्रीन् धरण्यां न्यपतद्व्यसुः। ततः सूक्ष्मतरं ज्योतिः कृष्णमाविशदद्भुतं पश्यतां सर्वभूतानां यथा चैद्यवधे नृप। विदुरथस्तु तद्भ्राता भ्रातृशोकपरिप्लुतः आगच्छद् असि चर्मभ्याम् उच्छ्वसन्तज्जिघांसया। तस्य चापततः कृष्णश्चक्रेण क्षुरनेमिना शिरोजहार राजेन्द्र सकिरीटं सकुण्डलम्। एवं सौभं च साल्वं च दन्तवक्त्रं सहानुजं हत्वा दुर्विसहानन्यैरीडितः सुरमानवैः मुनिभिः सिद्धगन्धर्वैर्विद्याधरमहोरगैः अप्सरोभिः पितृगणैर्यक्षैः किन्नरचारणैः उपगीयमान विजयः कुसुमैरभिवर्षितः। वृतश्च वृष्णिप्रवरैर्विवेशालङ्कृतां पुरीम्। एवं योगेश्वरः कृष्णो भगवान् जगदीश्वरः ईयते पशुदृष्टीनां निर्जितो जयतीति सः। श्रुत्वा युद्धोद्यमं रामः कुरूणां सह पाण्डवैः तीर्थाभिषेकव्याजेन मध्यस्थः प्रययौ किल। स्नात्वा प्रभासे सन्तर्प्य देवर्षि पितृमानवान् सरस्वतीं प्रति स्रोतं ययौ ब्राह्मणसंवृतः। पृथूदकं बिन्दुसरस्त्रितकूपं सुदर्शनं विशालं ब्रह्मतीर्थं च चक्रं प्राचीं सरस्वतीं यमुनामनुयान्येव गङ्गामनु च भारत। जगाम नैमिषं यत्र ऋषयः सत्रमासते तमागतमभिप्रेत्य मुनयो दीर्घसत्रिणः
अभिनन्द्य यथा न्यायं प्रणम्योत्थाय चार्चयन् सोर्चितः सपरिवारः कृतासनपरिग्रहः रोमहर्षणमासीनं महर्षे शिष्यमैक्षत अप्रत्युत्थायिनं सूतम् अकृत प्रौखणाञ्जलिम् अध्यासीनं च तान् विप्रान् चुकोपोद्वीक्ष्य माधवः कस्माद् असाभिमान् विप्रान् अध्यास्ते प्रतिलोमजः धर्मपालांस्तथैवास्मान् वधमर्हति दुर्मतिः ऋषेर्भगवतो भूत्वा शिष्योधीत्य बहूनि च सेतिहासपुराणानि धर्मशास्त्राणि सर्वशः अदान्तस्य विनीतस्य वृथा पण्डितमानिनः न गुणाय भवन्ति स्म नटस्येवाजितात्मनः एतदर्थो हि लोकेऽस्मिन् अवतारो मया कृतः बध्या मे धर्मध्वजिनस्ते हि पातकिनोऽधिकाः एतावदुक्त्वा भगवान् निवृत्तो सद्वधादपि भावित्वा तं कुशाग्रेण करस्थेन हनत् प्रभुः हाहेति वादिनः सर्वे मुनयः खिन्नमानसाः ऊचुः सङ्कर्षणं देवम् अधर्मस्ते कृतः प्रभो अस्य ब्रह्मासनं दत्तम् अस्माभिर्यदुनन्दनः आयुश्चात्माक्लमं तावद् यावत् सत्रं समाप्यते अजानतैवाचरितस्त्वया ब्रह्मवदो यथा योगेश्वरस्य भवतो नाम्ना योऽपि नियामकः यद्येतद् ब्रह्महत्यायाः पावनं लोकपावनः चरिष्यति भवान् लोकसङ्ग्रहो नन्यचोदितः। श्रीभगवानुवाच करिष्ये वदनिर्वेशं लोकानुग्रहकाम्यया नियमः प्रथमे कल्पे यावान् स तु विधीयताम् दीर्घमायुर्बतैतस्य सत्त्वमिन्द्रियमेव च आशासितं यत्तद्ब्रूत साधये योगमायया ऋषय ऊचुः अस्त्रस्य तव वीर्यस्य मृत्योरस्माकमेव च यथा भवेद्वचः सत्यं तथा राम विधीयताम्। श्रीभगवानुवाच आत्मा वै पुत्र उत्पन्न इति वेदानुशासनं तस्माद् अस्य भवेद् वक्ता आयुरिन्द्रियसत्त्ववान् किं वः कामो मुनिश्रेष्ठा ब्रूताहं करवाण्यथा अजानतस्त्वपचितिं यथा मे चिन्त्यतां बुधाः। ऋषय ऊचुः इल्वलस्य सुतो घोरो बल्वलो नाम दानवः स दूषयति नः सत्रम् एत्य पर्वणि तं पापं जयिदासारः तन्नः शुश्रूषणं परं पूयशोणितवीण्मूत्रसुरामांसाभिवर्षिणं ततश्च भारतं वर्षं परीत्य सुसमाहितः चरित्वा 12 मासान् तीर्थस्नायि विशुध्यसे। हरिः ओम तत्सत्। श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे उत्तरार्धे बलदेवचरिते बल्वलवधोपक्रमो नाम 8सप्ततितमोऽध्यायः। श्रीबालकृष्णचरणार्पणमस्तु। ओं नमो भगवते वासुदेवाय कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। श्रीकृष्ण गोविन्द हरे मुरारे हे नाथ नारायण वासुदेव। श्रीकृष्ण गोविन्द हरे मुरारे हे नाथ नारायण वासुदेव। अनंत वैकुंठ मुकुंद कृष्ण गोविंद दामोदर माधवेति। श्रीकृष्ण गोविंद हरे मुरारे हे नाथ नारायण वासुदेव। ओं नमो भगवते वासुदेवाय। अथ 79तमोऽध्यायः। श्रीशुक उवाच ततः पर्वण्युपावृत्ते प्रचण्डः पांशुवर्षणः भीमो वायुरभूद्राजन् पूयगन्धस्तु सर्वशः। ततो मेद्यमयं वर्षं बल्वलेन विनिर्मितं
अभवद् यज्ञशालायां स्वन्वदृश्यत शूलदृक् तं विलोक्य बृहत्कायं भिन्नाञ्जनचयोपमं तप्तताम्रशिखाश्मश्रुं दंष्ट्रोग्रभ्रुकुटीमुखं सस्मारमुसलं रामः परसैन्यविदारणं हलं च दैत्यदमनं ते तूर्णमुपतस्थतुः तमाकृष्य हलाग्रेण बल्वलं गगने चरं मुसलेनाहनत् क्रुद्धो मूर्ध्नि ब्रह्मद्रुहं बलः सोपतद् भुवि निर्भिन्न ललाटो सृक्समुत्सृजन् मुञ्चन् आर्तस्वरं शैलो यथा वज्रहतोरुणः संस्तुत्य मुनयो रामं प्रयुज्यापि तथाशिषः अभ्यसिञ्चन् महाभागा वृत्रघ्नं विबुधा यथा वैजयन्तीं ददुर्मालां श्रीधामां लानपङ्कजां रामाय वाससी दिव्ये दिव्यान्याभरणानि च अथ तैरभ्यनुज्ञातः कौशिकीमेत्य ब्राह्मणैः स्नात्वा सरोवरमगात् यतः सरयुरास्रवत् अनुस्रोतेन सरयुं प्रयागम् उपगम्य सः स्नात्वा सन्तर्प्य देवादीन् जगाम पुलहाश्रमं गोमतीं गण्डकीं स्नात्वा विपासां सोणाप्लुतः गयां गत्वा पितॄन् इष्ट्वा गङ्गासागरसङ्गमे उपस्पृश्य महेन्द्राद्रौ रामं दृष्ट्वाभिवाद्य च सप्तगोदावरीं वेणां पम्पां भीमरथिं ततः स्कन्दं दृष्ट्वा ययौ रामः श्रीशैलं गिरिशालयं द्रविडेषु महापुण्यं दृष्ट्वाद्रिं वेङ्कटं प्रभुः कामकोशिणीं पुरीं काञ्चीं कावेरीं च सरिद्वरां श्रीरङ्गाख्यं महापुण्यं यत्र सन्निहितो हरिः ऋषभाद्रिं हरे क्षेत्रं दक्षिणां मथुरां तथा सामुद्रं सेतुमगमन् महापातकनाशनं तत्रायुतमदाद्धेनुर्ब्राह्मणेभ्यो हलायुधः कृतमालां ताम्रपर्णिं मलयं च कुलाचलं तत्रागस्त्यं समासीनं नमस्कृत्याभिवाद्य च योजितस्तेन चाशीर्भिरनुज्ञातो गतोर्णवं दक्षिणं तत्र कन्याख्यां दुर्गां देवीं ददर्शसः ततः फाल्गुनमासाद्य पञ्चाशरसमुत्तमं विष्णुः सन्निहितो यत्र स्नात्वा स्पर्शद्गवायुतं ततो विभ्रज्य भगवान् केरलां स्तुत्रिगर्तकान् गोकर्णाख्यं शिवक्षेत्रं सान्निध्यं यत्र दुर्जटेः आर्यां द्वैपायनीं दृष्ट्वा शूर्पारकमगाद्बलः तापीं पयोष्णीं निर्विन्ध्याम् उपस्पृश्याथ दण्डकं प्रविश्य रेवामगमद् यत्र माहिष्मती पुरी मनुतीर्थमुपस्पृश्य प्रभासं पुनरागमत् श्रुत्वा द्विजैः कथ्यमानं कुरु पाण्डवसंयुगे सर्वराजन्यनिधनं भारं मेने हृतं भुवः स भीमदुर्योधनयोर्गदाभ्यां युध्यतोर्मृधे वारयिष्यन् विनशनं जगाम यदुनन्दनः युधिष्ठिरस्तु तं दृष्ट्वा यमौ कृष्णार्जुनावपि अभिवाद्याभवं स्तूष्णीं किं विभिक्षुरिहागतः गदापाणि उभौ दृष्ट्वा संरब्धौ विजयैषिणौ मण्डलानि विचित्राणि चरन्ताविदमब्रवीत् युवां तुल्यबलौ वीरौ हे राजन् हे वृकोदर एकं प्राणाधिकं मन्ये उतैकं शिक्षयाधिकं तस्माद् एकतरस्येह युवयोः समवीर्ययोः न लक्ष्यते जयोन्यो वा विरमत्वफलोरणः न तद्वाक्यं जगृहतुर्बद्धवैरौ नृपार्थवत् अनुस्मरन्तावन्योन्यं दुरुक्तं दुष्कृतानि च दिष्टं तदनुमन्वानो रामो द्वारवतीं ययौ उग्रसेनादिभिः प्रीतैर्ज्ञातिभिः समुपागतः तं पुनर्नैमिषं प्राप्तं ऋषयो याजयन्मुदा क्रत्वङ्गं क्रतुभिः सर्वैर्निवृत्ताखिलविग्रहं तेभ्यो विशुद्धविज्ञानं भगवान् व्यतरद् विभुः येनैवात्मन्यदो विश्वम् आत्मानं विश्वगं विदुः स्वपत्न्या ववृतः स्नातो ज्ञातिबन्धुसुहृदवृतः रेजे स्वज्योत्स्नयेवेन्दुः सुवासा सुष्ठ्वलङ्कृतः ईदृग्विधान्यसङ्ख्यानि बलस्य बलशालिनः अनन्तस्य प्रमेयस्य मायामर्त्यस्य सन्तिः योऽनुस्मरेत रामस्य कर्माण्यद्भुतकर्मणः सायं प्रातरनन्तस्य विष्णोः सदयितो भवेत्। हरिः ओम तत्सत्। श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे उत्तरार्धे
बलदेवतीर्थयात्रानिरूपणं नाम 89तमोऽध्यायः। श्रीबालकृष्णचरणार्पणमस्तु। ॐ नमो भगवते वासुदेवाय। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। जय श्रीमन्नारायण।